वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। धन्यवादः महोदय। धन्यवादः महोदय। श्रीगुरुभ्यो नमः। श्रीगुरुभ्यो नमः। नमस्ते भगिनी। नमस्ते चैत्र महोदय। अस्तु, किमपि संशयः अस्ति वा? कृते तु नास्ति। अस्तु, पुनरावर्तनं कुर्मः। तदनन्तरं गतसप्ताहे वयं निजन्तविषये पठितवन्तः। निजन्तः इत्युक्ते प्रेरणार्थकाः, आज्ञा नो चेत् प्रार्थना इति अर्थः। अत्र अनिजन्तानि रूपाणि पठति, किन्तु निजन्तरूपाणि पाठयति। तादृशमेव हसति, हासयति, लिखति, लेखयति, खादति, खादयति, पिबति, पाययति, ददाति, दापयति। एतादृशं निजन्तरूपाणि भवन्ति। सर्वत्र अयति अयति इति अन्ते श्रूयते। उदाहरणानि पश्यामः। कोऽपि पठति वा? अहं पठामि वा? हम्म। अम्बा वार्तां जानाति। जनकः अम्बां वार्तां ज्ञापयति। अर्थः कः? जनकः अम्बां जनकः अम्बां प्रेरयति, वार्तां ज्ञापयितुं प्रेरयति। सम्यक्। लता शालां गच्छति। अग्रजा लतां शालां गमयति। तत्र अग्रजा लतायाः प्रेरकः अस्ति, तां प्रेरयति शालां गन्तुम् इति। बालकः आसन्दात् पतति। महेशः बालकम् आसन्दात् पातयति। महेशः बालकं पातयति इत्युक्ते महेशः एव प्रेरकः, तत्र बालकं पातयति। अनुजा चित्रं पश्यति। सखी अनुजां चित्रं दर्शयति। सखी तत्र प्रेरिका अस्ति अनुजायाः कृते। चित्रं तां दर्शयति सखी। अतिथिः उपविशति। गृहस्थः अतिथिम् उपवेशयति। गृहस्थः प्रेरकः अस्ति, अतिथिम् उपवेशयति। तत्र अतिथिं प्रेरिका। सम्यक्, धन्यवादः महोदय। धन्यवादः। अत्र निच् इति 12 सनादिप्रत्ययेषु अन्यतमः। यथा सन् इति प्रत्ययः सनादिप्रत्ययः, तादृशं निच् अपि एकः सनादिप्रत्ययः। अयं प्रत्ययः सर्वेभ्यः धातुभ्यः विधीयते। सर्वेषु धातुषु निजन्तरूपाणि भवन्ति। तत्र निच् नकारः अस्ति, इकारः अस्ति, चकारः अस्ति, किन्तु लोपः भवति। इत्वर्णाः भवन्ति, नकारः चकारः, अतः तस्य लोपः भवति। केवलं इ एव अवशिष्यते। अतः निच् प्रत्ययः इत्युक्ते इकारः। आदौ नकारचकारयोः लोपः भवति, अतः केवलं इ। अत्र कथं वयं निजन्तधातुः प्राप्नुमः? निजन्तधातुं समीकरणमस्ति, इक्वेशन् अस्ति। धातुः योगः निच् प्रत्ययः निजन्तधातुं सिद्ध्यति। निजन्तधातुः कथं सिद्ध्यति इत्युक्ते धातुः योगः निच् प्रत्ययः। अतः निजन्तधातुः नूतनधातुः, आतिदेशिकधातुः इति उच्यन्ते। यथा सन्नन्तः अपि आतिदेशिकधातुः, नूतनधातुः, तादृशं
निजन्तधातुः अपि नूतनधातुः। आतिदेशिकधातुः इत्युक्ते तत्र धातुपाठे नास्ति इति अर्थः। उदाहरणं काद् इति धातुः निच् प्रत्ययः इ, अतः नूतनधातुः निजन्तधातुः सिद्ध्यति कादि इति। तादृशमेव अन्येषु धातुषु अपि पट् इत्यस्य निजन्तधातुः पाटि, लिक् इत्यस्य निजन्तधातुः लेखि, हस् हसि, दा दापि, बोधि बुद् बोधि। एतादृशं नूतननिजन्तधातुः सिद्ध्यन्ति। अत्र एतेषु सर्वेषु धातुषु अन्ते इ इति श्रूयते। पाटि, टी, लेखि, कि, सर्वत्र इकारः तत्र श्रूयते। अतः एव निजन्तः इति उच्यन्ते। निच् प्रत्ययः इ एव अन्य सर्वेषु धातुषु अन्ते श्रूयते, अतः एव निजन्तः, निच्सन्तः, निच् प्रत्ययः अन्ते अस्ति इति अर्थः। तत्र कादि इति नूतननिजन्तधातुः। तत्र आदौ कादि इत्यस्य पृथक् कुर्मः। पृथक् कृत्वा किं भवति? काद् योगः इ, तदनन्तरं तिङ् प्रत्ययः अस्ति। इ स्थाने अय इति आदेशः भवति। इ स्थाने अय इति कथम् आदेशः भवति इति अनन्तरं पश्यामः, किन्तु इदानीं जानन्तु तत्र इ स्थाने अय इति आदेशः भवति। अतः खादयति, निजन्तलट् रूपं खादयति। खादि इति निजन्तधातुः, खादयति इति तस्य लट्लकाररूपं। यथा पट् इति धातुः अस्ति चेत् पठति इति भवति, तादृशं खादि इति निजन्तधातुः, तस्य निजन्तरूपं खादयति। किमपि तत्र पाठि लेखि हासि न भवति वा? हासि एव महोदय। अस्तु, क्षम्यतां, धन्यवादः। धन्यवादः। हासि एव। अत्र यदा भ्वादिगणे विकरणप्रत्ययः अ इति भवति, तादृशं तत्रापि सर्वेषु सर्वेषु निजन्तधातुषु अपि यथा भ्वादिगणे अकारः इति विकरणप्रत्ययः योजनीयं, तादृशं तत्रापि योजनीयं। निजन्ते अकारः इति योजनीयम्। अत्र पठति इति भ्वादिगणे अस्ति चेत् यथा पट् योगः अयोगः ति भवति, तादृशं निजन्ते अपि भवति, सन्नन्ते अपि तादृशमेव। अतः सर्वेषु आतिदेशिकधातुषु वयं पश्यामः चेत् भ्वादिगण इव तस्य रूपाणि, तेषां रूपाणि भवन्ति। तत्र कादि इति निजन्तधातुः, तत्र अकारः विकरणप्रत्ययः, ति इति तिङ् प्रत्ययः। पृथक् कुर्मः, यदा पूर्वं वयं दृष्टवन्तः तादृशं तत्रापि पृथक् पृथक् कृत्वा काद् योगः इ इति भवति। तदनन्तरं विकरण तिङ् प्रत्ययः अस्ति। इदानीं किं भवति? इ स्थाने ये इति आदेशः भवति, गुणः भवति, गुणकार्यं भवति। तदनन्तरं ए अनन्तरम् अकारः अस्ति इति कारणेन सन्धिकार्यमपि भवति। एचोयवायावः इति सन्धिकार्यमपि भवति, अतः खादयति इति सिद्ध्यति। निच् प्रत्ययः मुख्यतः अर्थद्वये भवति। स्वार्थे निच् अपि अस्ति, प्रेरणार्थे निच् अपि अस्ति। स्वार्थे निच् इत्युक्ते किम्? सर्वेषु गणेषु भवति वा स्वार्थे निच्? नो चेत् केवलं दशमगणे चुरादिगणे एव भवति वा? चुरादिगणे एव भवति। चुरादिगणे एव स्वार्थे निच् भवति, अन्येषु गणेषु न। निच् प्रत्ययः स्वार्थे अस्ति इत्युक्ते धातोः एव अर्थपोषणं करोति इति अर्थः। उदाहरणार्थं पश्यामः, तत्र चुरादिगणे निच् प्रत्ययः भवति एव,
यदा तत्र विकरणप्रत्ययः योजनीयं तादृशं निच् प्रत्ययः अपि योजनीयमेव चुरादिगणे। तत्र चुरादिगणे चोरयति, चिन्तयति, गणयति, क्षालयति, मार्जयति, प्रेषयति, कथयति एतादृशं रूपाणि सिद्ध्यन्ति। ये धातवः स्वार्थे विधीयते इत्युक्ते यथा पठति इत्युक्ते पठनं करोति, तादृशं चोरयति इत्युक्ते चोरणस्य कार्यं करोति इति अर्थः। चिन्तयति इत्युक्ते चिन्तनकार्यं करोति इति अर्थः। तादृशम् एव अन्ये धातवः अपि। उदाहरणं पश्यामः। अत्र आदौ प्रेरणार्थे निच् विषये अपि पश्यामः, तदनन्तरं स्वार्थे उदाहरणं, प्रेरणार्थे उदाहरणमपि पश्यामः। प्रेरणार्थे निच् सर्वेषु गणेषु भवति। प्रथमगणे अपि भवति, द्वितीयगणे अपि भवति, तादृशं दशगणेषु प्रेरणार्थे निच् भवति एव। वादिगणतः चुरादिगणपर्यन्तं सर्वेषु गणेषु निच् प्रत्ययः भवति प्रेरणार्थे। प्रथमगणतः नवमगणपर्यन्तं निजन्तरूपाणि वयं दृष्ट्वा ज्ञातुं शक्नुमः। अत्र अनिजन्तरूपाणि पठति, निजन्तरूपाणि पाठयति। तादृशं हसति, हासयति। एतादृशं वयं निजन्तरूपं किम्, अनिजन्तरूपं किम् इति वयं ज्ञातुं शक्नुमः दृष्ट्वा एव। रूपाणि एव भेदः अस्ति, सन्ति। किन्तु दशमगणे स्वार्थे निच् अपि चोरयति एव, प्रेरणार्थे निच् अपि चोरयति एव। केवलं पदं दृष्ट्वा वयम् अर्थभेदः ज्ञातुं न शक्नुमः। समानमेव भवति रूपे, किन्तु अर्थे भेदः अस्ति। अतः सम्पूर्णवाक्यं दृष्ट्वा एव वयं ज्ञातुं शक्नुमः तत्र स्वार्थे निच् अस्ति वा, प्रेरणार्थे निच् अस्ति वा इति। उदाहरणम्, अम्बा चित्रं मार्जयति इत्युक्ते अम्बा मार्जनकार्यं करोति, चित्रस्य मार्जनकार्यं करोति इति अर्थः। अम्बा सेवकेन चित्रं मार्जयति इत्युक्ते अम्बा सेवकं प्रेरयति, मार्जनं करोतु इति प्रेरयति। अतः सेवकः चित्रस्य मार्जनं करोति। अतः प्रथमवाक्यं स्वार्थे निच् इति भवति, द्वितीयवाक्यं प्रेरणार्थे निच् इति भवति। तत्र किमपि संशयः अस्ति वा? स्पष्टं वा? स्पष्टं। चैत्र महोदय, धन्यवादः महोदय। आं भगिनी, स्पष्टमस्ति। अस्तु। तदनन्तरं केचन विशेषनियमाः सन्ति। अत्र आकारान्त धातुः सन्ति चेत्, धातवः सन्ति चेत् तत्र पकारस्य आगमः भवति। आकारान्त धातूनां पकारागमः भवति। केवलं पा धातौ यकारागमः भवति, अपवादः। सर्वेषु आकारान्त धातुषु पकारस्य आगमः एव भवति, किन्तु तत्रापि एकः अपवादः अस्ति। पा धातौ यकारस्य आगमः भवति। अतः एव पा तस्य निजन्तरूपं, निजन्तधातुः पायि। अन्येषु आकारान्त धातुषु दापि, दापि, न्या न्यापि अत्र पकारः अस्ति, किन्तु पा धातौ यकारः अस्ति। यदा धातोः मूलरूपस्य अन्ते एकारः, ऐकारः, ओकारः अथवा औकारः आगच्छति, तदा तस्य स्थाने आकारः आदेशः भवति। अतः तेषां रूपाणि अपि यथा आकारान्त धातुषु भवति तादृशं तत्र यजन्तधातुषु अपि भवति। किमर्थं तत्र आकारादेशः भवति चेत् एतेन सूत्रेण आदेश उपदेशे अशिति एतस्य सूत्रस्य कारणेन एव तत्र यजन्त धातवः सर्वेषु अपि आकारादेशः भवति। अतः एव द्यै ध्या इति भवति। तदनन्तरं यथा दा दापि पकारस्य आगमः भवति तादृशं तत्रापि। अतः द्या द्यापि, त्रै त्रा इति भवति, तदनन्तरं त्रापि।
किन्तु सर्वेषु धातुषु क्षम्यताम् उपधावर्णः अकारः अस्ति चेत् तत्र वृद्धिकार्यं भवति। यथा पट् इति अस्ति चेत् तत्र पकारः अस्ति, अकारः अस्ति, टकारः अस्ति, उपधावर्णः अकारः अस्ति, टकारात् पूर्वम् अस्ति अकारः, सः एव उपधावर्णः। तत्र निजन्तधातुरूपं पाटी इति भवति। तादृशं हस् इत्युक्ते हासी इति भवति। तत्र वृद्धिकार्यं भवति, अकारस्य वृद्धिकार्यं भवति। किन्तु तादृशं सर्वेषु धातुषु न भवति। के धातुषु न भवति इत्युक्ते यत्र मकारान्तधातवः सन्ति तेषु अकारस्य वृद्धिकार्यं न भवति। अतः गम् गमि एव, गामि नास्ति। तत्र अकारः एव उपधावर्णः, किन्तु तस्य वृद्धिः न भवति। तादृशं नं नमि, भ्रं भ्रमि, रं रमि। मकारान्तधातुषु न भवति वृद्धिकार्यम्, अकारस्य वृद्धिकार्यम्। एकनिमिषम्। तत्र यत्र धातुषु अकारोत्तरः संयोगः आवर्णात् परे संयुक्तवर्णः भवति चेत् तत्रापि वृद्धिकार्यं न भवति। अत्र उपधावर्णः अकारः एव नास्ति। उपधावर्णः अकारः अस्ति चेदेव वृद्धिकार्यमपि भवति, किन्तु तत्र उपधावर्णः अकारः नास्ति। अत्र वन्द् इति धातु, तत्र दकारः अस्ति, नकारः अस्ति, अकारः अस्ति। तत्र उपधावर्णः इत्युक्ते नकारः एव अस्ति, अकारः नास्ति। अतः तत्रापि वृद्धिकार्यं न भवति, अकारस्य वृद्धिकार्यं न भवति। तादृशमेव लम्ब् इति धातुः, तत्र मकारः एव उपधावर्णः, तत्रापि वृद्धिकार्यं नास्ति। कम्प् अपि तादृशमेव। अतः यत्र उपधावर्णः अकारः नास्ति तत्र वृद्धिकार्यं न भवति एव। संयुक्तावर्णेषु अपि तादृशमेव। तदनन्तरं निजन्ताः शब्दाः धातवः भवन्ति। सर्वेषु लकारेषु अपि रूपाणि भवन्ति एव, किन्तु निजन्ताः धातवः उभयपदिनः इत्युक्ते परस्मैपदीरूपमपि भवति, आत्मनेपदीरूपमपि भवति एव सर्वेषु धातुषु। किन्तु तत्र अपवादः अपि सन्ति। चतुर्षु धातुषु केवलं परस्मैपदीरूपम् एव, आत्मनेपदीरूपं नास्ति। दृ, नश्, कम्प्, युद् एतेषु धातुषु केवलं परस्मैपदीरूपम् एव, आत्मनेपदीरूपं नास्ति। अस्तु, इदानीं वयं पठामः कथं निजन्तरूपाणि भवन्ति इति। धातवः द्विविधा अस्ति, अजन्तदातवः, हलन्तदातवः इति। अजन्तदातवः इत्युक्ते धातोः अन्ते स्वरः भवति इति अर्थः। उदाहरणार्थं दि, नी, श्रु, भू, कृ, तृ एतेषु सर्वेषु धातुषु अन्ते स्वरः एव श्रूयते। तत्र इकारः, ईकारः, उकारः, ऊकारः, ऋकारः, ऋकारः इति सर्वेषु धातुषु अन्ते स्वरः श्रूयते। अतः एव अजन्तदातवः इति उच्यन्ते। अन्तिमवर्णस्य वृद्धिः भवति। वयं पूर्वं दृष्टवन्तः उपधावर्णः अकारः अस्ति चेत् तस्य वृद्धिः भवति इति। अत्र अजन्तधातुषु अन्तिमवर्णः इकारः वा, ईकारः वा, उकारः वा, ऊकारः वा, ऋकारः वा, ऋकारः वा अस्ति चेत् तेषां वृद्धिः
भवति। कथं भवति इति अनन्तरं पश्यामः। केवलं जानन्तु इदानीम् अत्र इगन्तवर्णाः, इगन्तवर्णाः इत्युक्ते इक् अन्तवर्णाः। इक् इत्युक्ते किं? प्रत्याहारः। इक् प्रत्याहारे के वर्णाः भवन्ति? कोऽपि वक्तुं शक्नोति वा? इ उ ऋ लृ। धन्यवादः। इ उ ऋ लृ इक्। तत्र अतः केवलम् इ उ ऋ ऋ विरलः अस्ति इति कारणेन तत्र न दर्शितवती। अतः इकारः उकारः ऋकारः अन्तेषां दीर्घवर्णाः अपि भवन्ति। हलन्तदातवः इत्युक्ते धातोः अन्ते व्यञ्जनं भवति। अजन्तधातुः इत्युक्ते स्वरः भवति। हलन्तधातुः इत्युक्ते हल् वर्णः व्यञ्जनम् अन्ते भवन्ति। यथा पट्, लिक्, बुद्, दृश्। तत्र टकारः, ककारः, धकारः, शकारः अस्ति अन्ते। ये सर्वे अपि व्यञ्जनानि। अतः हलन्तदातवः। तत्र उपधावर्णः अकारः अस्ति चेत् तस्य वृद्धिः भवति। यदि उपधावर्णः इकारः उकारः ऋकारः केवलं ह्रस्व इकारः ह्रस्व उकारः ह्रस्व ऋकारः भवति चेत् तेषां गुणः भवति। अतः इ स्थाने ए, उ स्थाने ओ, ऋ स्थाने अर् इति भवति। तत्र दीर्घ इकारः नास्ति, दीर्घ उकारः नास्ति, दीर्घ ऋकारः नास्ति। केवलं ह्रस्व इकारः ह्रस्व उकारः ह्रस्व ऋकारः इति स्मरन्तु। अत्र अजन्तधातुषु द्वयमपि अस्ति, ह्रस्व अपि अस्ति, दीर्घः अपि अस्ति, किन्तु हलन्ते केवलं ह्रस्वः एव। अन्ये स्वराः तत्र उपधावर्णः भवति चेत् किमपि परिवर्तनं न भवति। उदाहरणानि पश्यामः। आदौ अजन्तधातुषु डि इति अस्ति चेत् तस्य निजन्तरूपं ढायि। नि इति अस्ति चेत् नायि। श्रु श्रावि, भू भावि, कृ कारी, तृ तारि। एतादृशम् अजन्तधातुषु भवति। पट् इति हलन्तधातुः तत्र पाटी। लिक् लेकी। गुणकार्यं भवति। लि ले इति भवति। इ स्थाने ए। बुद् बोधि। तत्रापि गुणकार्यम्। उ स्थाने ओ। दृश् दर्शि। ऋ स्थाने अर्। किन्तु यदा उपधावर्णः किमपि अन्ये स्वराः भवति चेत् तत्र का इति अस्ति, क्री इति अस्ति, कु इति अस्ति, आ इ उ इति उपधावर्णाः सन्ति। तत्र किमपि परिवर्तनं नास्ति, केवलं निच् प्रत्ययः इ योजनीयम्। अतः काद् कादि, क्रीड् क्रीडि, कूज् कूजि इति भवति। अत्र गुणकार्यम् इति उक्तवती। गुणकार्यम् इत्युक्ते गुणसन्धिः वा? कोऽपि वक्तुं शक्नोति वा? नास्ति, गुणसन्धिः अन्यः नास्ति। गुण अतः न गुणादेशः इत्युक्ते गुणसन्धिः न, भिन्नकार्यं। गुणसन्धौ द्वयोः वर्णयोः मेलनेन तृतीयवर्णस्य निर्माणं भवति। उदाहरणार्थम् अत्र गण इति अस्ति, ईशः इति अस्ति। अकारः ईकारस्य स्थाने एकारादेशः भवति। द्वयोः वर्णयोः स्थाने एकः वर्णः आदेशः भवति। सन्धि कार्यमस्ति चेत् तत्र गुणसन्धौ तादृशं भवति। किन्तु गुणे यथा गुणकार्यं नो चेत् गुणादेशः इति वदन्ति चेत् तत्र केवलम् एकस्य वर्णस्य स्थाने एकः वर्णः एव आदेशः भवति। तत्र सन्धिकार्यं नास्ति। अतः इकारः वा ईकारः वा अस्ति चेत् तस्मिन् स्थाने एकारः, उकारः ऊकारः अस्ति चेत् तस्मिन् स्थाने
ओकारः ऋकारः वा ऋकारः अस्ति चेत् तस्मिन् स्थाने अर् इति गुणादेशः भवति गुणसन्धिः न उदाहरणं पश्यामः चेत् जी इति धातुः विकरणप्रत्ययः अकारः तिङ् प्रत्ययः ति पृथक् पृथक् कृत्वा जकारः इकारः इति भवति तदनन्तरम् ई स्थाने केवलम् इकारस्य स्थाने एकारादेशः भवति तदनन्तरं सन्धिकार्यं भवति एचोयवायवः अतः ए अनन्तरम् अकारः अस्ति अतः सन्धिकार्यं भवति अतः एव ए स्थाने ऐ इति आदेशः भवति जयति इति रूपं सिद्ध्यति जयति इति रूपं सामान्य लट् रूपं निजन्तधातुः निजन्तरूपं न किन्तु उदाहरणार्थम् अहम् अत्र दर्शयामि अतः एतादृशमेव निजन्तधातुषु अपि भवति पश्यामः अत्र एतदेव समीकरणम् इक्वेशन् धातुः योगः निच् प्रत्ययः निजन्तधातुः सिद्ध्यति धी इति धातुः अजन्तधातुः पृथक् कुर्मः चेत् डकारः योगः इ निच् प्रत्ययः इ अस्ति एव तत्र गुणकार्यं क्षम्यतां वृद्धिकार्यं भवति किमर्थं वृद्धिकार्यम् इत्युक्ते वयं पूर्वमेव दृष्टवन्तः यदा अजन्त धातवः सन्ति चेत् तस्मिन् तेषु यदा अन्तिमवर्णः इकारः वा ईकारः वा उकारः वा ऊकारः वा ऋकारः वा ऋकारः वा सन्ति चेत् तत्र किं भवति वृद्धिकार्यं भवति अजन्तधातुषु वृद्धिकार्यं भवति अतः ई स्थाने ऐ इति वृद्धिवर्णः ऐकारः आदेशः भवति तदनन्तरम् एचोयवायावः तत्र आ इति आदेशः अतः ऐ स्थाने आय् अतः डाय् योगः इ डायि इति निजन्तधातुः सिद्ध्यति किमपि संशयः अस्ति वा पश्यतु अतः अजन्तधातवः सन्ति चेत् तत्र किं भवति इत्युक्ते वृद्धिकार्यमेव भवति यदा उपधावर्णः इकारः उकारः ऋकारः अस्ति चेत् तत्र गुणकार्यं भवति तत्र एव भेदः अजन्तधातवः तत्र भिन्नकार्यं वृद्धिकार्यं हलन्तधातुषु गुणकार्यम् तदनन्तरम् अत्र किञ्चित् सरलः पद्धतिः अपि अस्ति इत्युक्ते केवलम् एकं सोपानं वयं विहाय अत्र यदा अन्ते इकारः वा ईकारः वा अस्ति चेत् डायरेक्ट् सब्स्टिट्यूशन् कुर्वन्तु आ इति कथं सिद्ध्यति वयं जानीमः ई स्थाने ऐ इति वृद्धिवर्णः आदेशः भवति तदनन्तरम् आ इति भवति एचोयवायावः इति सन्धिकारणेन वयम् एतत् सोपानं त्यक्त्वा डायरेक्ट् सब्स्टिट्यूशन् कुर्मः चेत् तत्र इकारः अन्ते भवति इति कारणेन आ इति तत्र स्थापयन्तु डायि एतादृशमपि वयं कर्तुं शक्नुमः अत्र डायि इति निजन्तधातुः तदनन्तरं पृथक् कुर्मः चेत् डाय् योगः इ विकरणप्रत्ययः तिङ् प्रत्ययः तत्र गुणकार्यं भवति आदौ वृद्धिकार्यं निजन्तधातुः कथं सिद्ध्यति इत्युक्ते वृद्धिकार्यं किन्तु तदनन्तरं यदा वयं विकरणप्रत्ययः तिङ् प्रत्ययः योजयामः तस्मिन् समये ई स्थाने ए इति गुणकार्यं भवति तदनन्तरं सन्धिकार्यमपि भवति अतः डाययति इति लट् रूपं निजन्तलट् रूपं सिद्ध्यति तत्रापि वयं सरलतया किञ्चित् सोपानानि त्यक्त्वा वयं लेखितुं शक्नुमः किमर्थम् इत्युक्ते अत्र डायि इति निजन्तधातुः अस्ति चेत् डाय् पृथक् कुर्वन्तु
इकारः अनन्तरम् अस्ति, अकारः अस्ति, ति अस्ति, ये सर्वे अपि योजयित्वा किं भवति इत्युक्ते आदौ एकारः भवति, तदनन्तरम् ऐ भवति, अतः अन्ते अयति इत्येव भवति। इकारः अकारः ति स्थाने अन्ते किं भवति इत्युक्ते अयति इत्येव भवति, सर्वदा तादृशमेव भवति। अतः सर्वेषु धातुषु अपि वयम् एतादृशं कर्तुं शक्नुमः। डायि इति निजन्तधातुः अस्ति चेत् डाय् योगः अयति, अतः डाययति इति भवति। अतः आदौ अभ्यासं कर्तुं समये एतादृशं सर्वाणि सोपानानि लिखन्तु, तदनन्तरम् एतादृशमपि वयं कर्तुं शक्नुमः। You don't have to keep writing all the steps every time. For the abhyasa, you can do few times like this, take few dhatus and do the steps. But once you get acquainted with it, then you can go for this shorter cut method. This short method you can use. अत्रापि पश्यतु, नी इति धातुः ईकारः अस्ति, अतः तत्र आ इति डायरेक्ट सब्स्टिट्यूशन कुर्मः, अतः नायि। तत्रापि वयं किं कुर्मः, किं भवति, यथा डायि तत्र डा योगः अयति, तादृशं ना योगः अयति, नाययति। अवगच्छति वा? किमपि प्रश्नः अस्ति चेत् पृच्छन्तु। नास्ति भगिनि। सुबलक्ष्मी महोदय, किमपि संशयः अस्ति वा? नास्ति भगिनि, तत्र स्पष्टमेव अस्ति। अस्तु, यथा वयम् इकारः इकारस्य स्थाने आ कृतवन्तः, तादृशम् उकारः ऊकारः अस्ति चेत् आव् इति भवति। क्षम्यताम्, एकनिमिषम्। क्षम्यताम्। अस्तु, अत्र पूर्वं वयम् ईकारान्तधातुविषये किम् अभवत् इति दृष्टवन्तः। इदानीम् उकारान्तधातुः अस्ति चेत् तत्र किं भवति, अत्रापि शकारः रेपः उकारः इति पृथक् पृथक् कृत्वा तत्र ऊ स्थाने औ इति वृद्धिकार्यं भवति। यथा ई स्थाने ऐ इति वृद्धिः भवति, तादृशम् ऊ स्थाने औ इति भवति। अतः अनन्तरम् औ स्थाने आव् इति सन्धिकार्येण आदेशः भवति, अतः श्राव् योगः ई श्रावि, नूतन निजन्तधातुः। तत्रापि तादृशमेव श्रावि पृथक् कुर्वन्तु, तदनन्तरम् ई स्थाने ये गुणकार्यमेव भवति। अतः सर्वदा यदा वयं विकरणप्रत्ययः तिङ् प्रत्ययः योजयामः, तस्मिन् समये ई स्थाने ए इति गुणकार्यमेव, ए स्थाने ऐ इति सन्धिकार्यमेव भवति सर्वेषु धातुषु। तत्र केवलं तत्र एव निजन्तधातुः यदा वयं प्राप्नुमः, तस्मिन् समये एव केषुचित् धातुषु वृद्धिकार्यं भवति, केषुचित् धातुषु गुणकार्यं भवति। अजन्तधातुः वा हलन्तधातुः वा किम् अस्ति इति पश्यन्तु। अजन्तधातुः अस्ति चेत् वृद्धिकार्यं, हलन्तधातुः अस्ति चेत् गुणकार्यं भवति। उपधावर्णः केवलम् इकारः उकारः ऋकारः अस्ति चेदेव गुणकार्यं भवति हलन्तधातुषु। यदा उपधावर्णः तत्र अकारः अस्ति,
तत्र वृद्धिकार्यं भवति, स्मरन्तु। अतः श्रावयति। तादृशं वयं किञ्चित् सरलः पद्धतिः अपि प्रयोगं कृत्वा अत्र पृथक् कुर्वन्तु। ऊ स्थाने डैरेक्ट् सब्स्टिट्यूशन् कुर्वन्तु आव् इति। उकारः ऊकारः अन्ते अस्ति चेत् तस्मिन् स्थाने आव् इति भवति, अतः श्रावि। तत्र किं भवति? सरलः पद्धतिम् उपयोगं कृत्वा श्रावि इति अस्ति चेत् निजन्तरूपं कथं सिद्ध्यति? किं करणीयम्? श्रावि गुणः भवति अयस्थाप्य एचोयवायवः अयति श्रावयति। अतः श्राव् तदनन्तरम् अयति इति योजयतु, श्रावयति। तादृशमेव ऊकारान्तः अस्ति चेदपि आव्येव, अतः भाव् योगः इ भावी। तत्रापि भाव् योगः अयति भावयति। अतः इकारः इकारः अस्ति चेत् आय्, उकारः ऊकारः अस्ति चेत् आव्। ऋकारः ऋकारः अस्ति चेत् किं भवति? किं भगिनि पुनः एकवारं वदतु। अन्तिमवर्णः इकारः ईकारः अस्ति चेत् आय् इति भवति। उकारः ऊकारः अस्ति चेत् आव् इति भवति। ऋकारः ऋकारः अस्ति चेत् किं भवति? आर् आर् इति भवति। आय् आव् आर्। अतः तत्रापि कृ इति धातुः पृथक् कुर्मः चेत् तत्र ऋकारस्य स्थाने आर् इति आदेशः भवति, वृद्धिकार्यं। तदनन्तरं सन्धिकार्यं किमपि नास्ति, तत्र केवलं योजनकार्यमेव, अतः कारि। तत्रापि कार्योगः पृथक् कृत्वा एतादृशं भवति। ए स्थाने ए गुणकार्यम्, अनन्तरम् ऐ, अतः कारयति। तत्र कृकारि इति अस्ति चेत् वयम् एतादृशमपि कर्तुं शक्नुमः। कार्योगः अयति कारयति। तृ धातौ अपि तादृशमेव। अतः ऋकारः ऋकारः वा आर् एव आदेशः भवति, अतः तत्रापि आर् तारि इति भवति। तदनन्तरं तार्योगः अयति तारयति। किमपि संशयः अस्ति वा? किमपि संशयः अस्ति वा? स्पष्टं भगिनि। स्पष्टम्। अस्तु। अतः इदानीं वयं कथं इकारः वा ईकारः वा उकारः वा इगन्तवर्णाः किमपि अन्ते भवति चेत् किं भवति इति दृष्टवन्तः। यदा आकारान्तः धातवः भवति, यदा एजन्तधातवः भवति, तत्र किं भवति? तत्र पकारस्य आगमः भवति, अतः आप् इति आदेशः भवति। अतः तत्र पृथक् कुर्मः, तत्र पकारस्य आगमः भवति, अतः आप् इति दापि। तदनन्तरं पृथक् कृत्वा दास्थाने आप् दापि इति एतादृशमपि एकं सोपानं, केवलम् एकं सोपानं विहाय वयम् एतादृशमपि कर्तुं शक्नुमः। तादृशमेव अन्येषु यजन्तधातुषु अपि तादृशमेव। तत्र दे इति अस्ति चेत् आदौ आकारादेशः भवति, धा इति भवति। तदनन्तरं यथा आकारान्तधातौ भवति तादृशमेव तत्रापि पकारस्य आगमः भवति,
अतः धापि। दो इति अस्ति चेत् दा इति आकारादेशः, तदनन्तरं पकारस्य आगमः, अतः दापि इति भवति। एकः दा धातुः, तस्य अर्थः टु गिव् इति अर्थः। दो इति धातुः, किन्तु आकारादेशः दा इति भवति, तत्र टु कट् इति अर्थः। गै धातुः अपि तादृशमेव, आकारादेशः भवति, अतः गा, तत्रापि पकारस्य आगमः, अतः गापि। तत्र क्री धातुः क्रापयति इति भवति। किमर्थं चेत् तत्र एकं सूत्रम् अस्ति, तस्य सूत्रे त्रयः धातवः, तेषु अपि आकारादेशः भवति। क्री धातुः, इ धातुः, जि धातुः, एतेषु त्रिषु धातुषु अपि आकारादेशः भवति, अतः एव क्री, क्रा, इ, आ, जि, जा इति भवति। आकारादेशः इत्युक्ते आकारान्तः अन्ते भवति, तत्रापि अतः पकारस्य आगमः भवति, अतः एव क्रापि। क्री धातुः क्रीणाति, तस्य अनिजन्त लट् रूपं, निजन्त धातुः क्रापि, तस्य निजन्त लट् रूपं क्रापयति। तत्र किमपि संशयः अस्ति वा? संशयः अस्ति चेत् पृच्छतु। अग्रे सरेम वा? स्पष्टं वा? भगिनी, अद्यापि इति धातु वा? आम्, अध्यापयति इति तस्य निजन्त लट् रूपम्। अध्यापकः इति वदामः किल, अध्यापकः, अध्यापिका। किञ्चित् दीर्घम् अस्ति, अतः किञ्चित् दीर्घम् अस्ति भगिनी, धातु एव बहु दीर्घम् अस्ति, अतः तत्र सर्वदा अदि इति उपसर्गः भवति। एतौ धातौ इकारः धातवः, तत्र नित्यम् अदि इति उपसर्गः भवति। तस्य रूपाणि सर्वदा अदि इति उपसर्गः सह एव भवति। अस्तु, अस्तु, अग्रे सरेम वा? अस्तु, तत्रापि शार्ट्कट् मेथड् उपयोगं कृत्वा दापि इति अस्ति चेत् दाप्योगः अयति, धापि तत्रापि गापि घाप्योगः अयति। एतादृशं वयं तत्रापि कर्तुं शक्नुमः। भवन्तः एव गृहपाठरूपेण कुर्वन्तु। द्यै इति धातौ किं भवति, त्रै इति धातौ किं भवति इति अहमपि तत्र गृहपाठे दास्यामि। त्रापयति, अत्र पकारस्य आगमः भवति किल, यजन्तदातवः ऐ इति अस्ति, त्रापयति। ध्यापयति, त्रापयति, कथं सिद्ध्यति इति सोपानानि, सर्वाणि सोपानानि लिखन्तु। केवलं शार्ट्कट् मेथड्। अस्तु, अतः अजन्तदातवः इत्युक्ते तत्र अकारान्तः, आकारान्तः, इकारान्तः, इकारान्तः, एतादृशं सर्वे स्वराः भवन्ति अन्तिमे। तत्र आकारान्तधातुषु पकारस्य आगमः भवति, तादृशं यजन्तधातुषु अपि आकारादेशः भवति इति कारणेन तत्रापि यथा आकारान्तधातौ पकारस्य आगमः भवति, तादृशं यजन्तधातौ अपि पकारस्य आगमः भवति। किन्तु यदा इगन्तवर्णाः अन्ते भवति, तत्र वृत्तिकार्यं भवति।
स्पष्टं वा? अस्तु, इदानीं हलन्तधातुषु यथा अजन्तधातवपि भवति तादृशमेव किञ्चित् भिन्नकार्यम्। अत्र उपधावर्णः अकारः अस्ति चेत् वयं ज्ञातवन्तः वृद्धिकार्यं भवति एव। अन्ये कार्याणि अपि यथा अजन्तधातुषु भवति तादृशं तत्रापि पाटि इति निजन्तधातुः पृथक् कुर्वन्तु। तदनन्तरम् ई स्थाने ए इति गुणकार्यं, तदनन्तरं सन्धिकार्यम्, अतः ऐ इति आदेशः भवति, अतः पाठयति। यदा उपधावर्णः इकारः अस्ति चेत् तत्र गुणवर्णः आदेशः भवति। अजन्तधातुषु वृद्धिकार्यं भवति, तत्र वृद्धिवर्णाः आदेशः भवति। अन्तिमवर्णः यदा इगन्तवर्णाः सन्ति चेत् तत्र हलन्तधातौ उपधावर्णः इकारः अस्ति चेत् एकारः इति गुणकार्यं भवति, अतः लिक् लेकि। ई स्थाने ए, अतः ली ले लेक् योगः ई लेकि। तत्रापि शार्ट्कट् मेथड् उपयोगं कृत्वा पाटि इति अस्ति चेत् तत्र पाट् योगः आयति, तादृशं लेकि इति अस्ति चेत् लेक् योगः आयति, एतादृशं भवति। उपधावर्णः उकारः अस्ति चेत् ओकारादेशः, अतः बो इति भवति। ई इति निच् प्रत्ययः योजयित्वा बोधि, तत्रापि बोध् योगः आयति, बोधयति। ऋकारः अस्ति चेत् अर्, अतः कर् कर्ष् इति भवति। ई इति निच् प्रत्ययः कर्षि, नूतननिजन्तधातुः कर्षि, तदपि कर्षयोगः आयति, कर्षयति। किमपि अन्ये स्वराः उपधावर्णे भवति चेत् तत्र किमपि परिवर्तनं नास्ति, केवलं निच् प्रत्ययः ई योजनीयं, क्रीडी इति भवति। तदनन्तरं पृथक् कुर्वन्तु, क्रीड् योगः आयति, क्रीडयति। तावदेव। अतः अजन्तधातवः सन्ति चेत् तत्र इकारः इकारस्य स्थाने आ इति भवति, उकारः उकारस्य स्थाने आ, ऋकारः ऋकारस्य स्थाने आर्। आकारान्तधातवः यजन्तधातवः सन्ति चेत् तत्र आप् इति आदेशः भवति। अतः एव स्मी स्मायि, शीशायि, श्रु श्रावि, भू भावि, स्मृ स्मारि, तृ तारि, स्ना स्नापि एतादृशम् अजन्तधातुषु भवति। हलन्तधातवः उपधावर्णः अकारः अस्ति चेत् तत्र वृद्धिकार्यं भवति, किन्तु अन्ये वर्णाः उपधावर्णः ह्रस्व इकारः अस्ति चेत् ए, ह्रस्व उकारः अस्ति चेत् ओ, ह्रस्व ऋकारः अस्ति चेत् अर्। अतः एव हस् हासि, तत्र अकारस्य उपधावर्णः अकारस्य वृद्धिः भवति, अतः आ इति भवति। किन्तु तत्र क्षिप् इति अस्ति चेत् तत्र गुणकार्यम्, अतः एव ई स्थाने ए, क्षि क्षे, नुद् नु नो, उ स्थाने ओ गुणवर्णः। दृश् ऋ स्थाने अर्, अतः दृश् दर्शी। किमपि अन्ये स्वराः उपधावर्णः भवति चेत् तत्र किमपि परिवर्तनं नास्ति, अतः केवलं निच् प्रत्ययः योजनीयं। काद् योगः इ कादि, क्रीड् योगः इ क्रीडि, कूज् योगः इ कूजि। किमपि संशयः अस्ति वा चैत्रमहोदये? नास्ति भगिनि, यदा अभ्यासं कुर्मः तदा स्पष्टं भवति मन्ये। अत्र हलन्तधातुषु किं भवति?
अदुपदा इति अस्ति चेत् तत्र वृद्धिकार्यम्, इदुपदा उदुपदा ऋदुपदा अस्ति चेत् तत्र गुणकार्यं भवति। अन्ये स्वराः भवति चेत् तत्र किमपि परिवर्तनं नास्ति, केवलं निच् प्रत्ययः इ योजनीयम्। भगिनी यदि रूपं जानीमश्चेत् एतत् सर्वं आवश्यकं भवति वा? न कथं आवश्यकं, न तत्र केवलम् अस्माकं ज्ञानार्थं तावदेव। नो चेत् अत्र भ्रमः भवति किल, किमर्थं क्री इति धातुः क्रापयति इति भवति, तत्र ईकारः एव अस्ति, किमर्थं तत्र क्री क्रापयति इति भवति, किमर्थं नी इति धातुः नाययति इति भवति, श्रु इति किमर्थं श्रावयति इति भवति, तत्र भ्रमः भवति। किन्तु एतादृशं वयं किमर्थं भवति इति ज्ञात्वा तत्र स्पष्टं भवति, भ्रमः न भवति, अतः रटनं कर्तुं समये सरलः भवति। अस्तु, निजन्तलट् रूपं पठति, तस्य निजन्तलट् रूपं पाठयति। यथा पट् इति धातुः अस्ति चेत्, औपदेशिकधातुः अस्ति चेत् सर्वेषु लकारेषु रूपाणि भवन्ति, तादृशं निजन्तधातुः यद्यपि आतिदेशिकधातुः तदापि तस्य रूपाणि अपि सर्वेषु लकारेषु अपि भवति एव। वयं लट् लोट् लृट् लङ् एतेषु लकारेषु कथं तस्य रूपाणि भवन्ति इति पश्यामः। तत्र लट् निजन्तलट् रूपं पाठयति, तस्य लृट् लकाररूपं पाठयिष्यति। केवलं तत्र यति पाठयति इति अस्ति किल लट् रूपं, यति पूर्वं इष् योजयतु, पाठयिष्यति। एतादृशमेव सर्वेषु धातुषु भवति, केवलम् इष् इति योजनीयं यति पूर्वं, तस्य लृट् लकाररूपं भवति। खादयति इत्युक्ते खादयिष्यति, हासयति इत्युक्ते हासयिष्यति। लङ् लकाररूपं कथं भवति? लङ् रूपेषु आदौ अयोजनीयं, सर्वेषु लङ् लकाररूपेषु अपि वयम् अकारं योजनीयमेव, तादृशं तत्रापि योजनीयं। तदनन्तरम् अन्तिमवर्णः ति स्थाने इत् भवति, अतः पाठयति आदौ अकारं योजनीयं, तदनन्तरं ति इत् इति भवति, अतः अपाठयत् इति तस्य निजन्त लङ् रूपम्। पाठयति इति लट् रूपं, पाठयिष्यति इति लृट्, लङ् अपाठयत्। यदि उपसर्गः अस्ति तर्हि लङ् रूपं किञ्चित् भिन्नः एव भवति। अत्र प्रवेशयति इति लट् निजन्तरूपं, किन्तु तस्य लङ् लकाररूपं किं भवति? उपसर्गः प्र, सर्वदा वयम् अकारः धातुपूर्वमेव योजनीयम्, अतः वेशयति तस्मात् पूर्वम् अकारः योजयतु, ति स्थाने इत्, अतः अवेशयत्। तत्र सन्धिकार्यं भवति, सवर्णदीर्घसन्धिकारणेन प्रावेशयत्, अयोगः आ इति भवति, अतः प्रयोगः अवेशयत्, प्रावेशयत्। निवेदयति अपि, नि इति उपसर्गः, अवेदयत् इति लङ् रूपं, निजन्त लङ् रूपं, तत्र यन् सन्धि भवति, अतः न्यवेदयत्। अतः उपसर्गः अस्ति चेत् किञ्चित् अवधेयं ददातु। अस्तु भगिनि। भगिनी अहम् एका एव अस्मि। आम् आम्, जानामि किम् अभवत् इति, शुभमहोदये गतवती। अस्तु, तत्र यदा लोट् रूपं भवति तत्र पाठयति ति स्थाने तु, यथा वयं पठति इत्युक्ते पठतु इति भवति सामान्य लट् रूपं, तादृशमेव तत्रापि
निजन्ते अपि ति स्थाने तु पाठयति पाठयतु तस्य लोट् रूपम् अतः लट् रूपं जानन्ति चेत् किञ्चित् सरलः भवति वयं लृट् लकाररूपे केवलं यति पूर्वम् इष् योजनीयं लङ् लकारे अ योजयतु आदौ तदनन्तरं ति इति भवति अतः पाठयति अपाठयत् तदनन्तरं लोट् रूपं ति स्थाने तु अतः पाठयति पाठयतु इति भवति लोट् रूपम् किमपि संशयः अस्ति वा भगिनि नास्ति भगिनि अस्तु अतः एतादृशं रूपाणि भवन्ति भगिनि पाठयति इष् अस्य तवतु रूपमपि अस्ति वा अनन्तरं तवतु रूपम् अस्ति किन्तु आदौ वयं लकाररूपाणि जानीमः तदनन्तरं लट् रूपं तवतु रूपं कृदन्तरूपाणि सर्वाणि वयं ज्ञास्यामः इदानीं लकाररूपं कथं भवति किम् इति जानन्तु तत्र उपसर्गः अस्ति चेत् कथं भवति इति स्पष्टं वा आं भगिनि अस्तु अभ्यासं कुर्मः वा भवती एव अस्ति अस्तु भगिनि नो चेत् स्थगयामः वा भगिनि कोऽपि नास्ति चेत् कुर्मः अस्तु भगिनि पठति तस्य निजन्त लट् रूपं किम् इति वदतु तदनन्तरं क्षम्यताम् पाठयति लृट् रूपं लृट् लृट् पाठयिष्यति केवलम् इष् योजनीयं यति पूर्वं लङ् अपाठयत् लोट् पाठयतु अस्य अभ्यासम् अस्ति भगिनि बालकेन्द्रे तत्र श्लोकानि पाठयामश्चेत् भवती वा पाठयतु गापयतु एतत् सर्वाणि उपयुक्तानि तत्र उपयुक्तमेव अटति आटयति इति भवति वा भगिनि अट् इति धातुः आटयति आटयति आटयिष्यति आटयत् सवर्णदीर्घसन्धि भवति आटयत् आटयति आटयतु अस्तु भ्रमति भ्रामयति भ्रामयति मकारान्तधातुः किल मकारान्तधातुषु वृद्धिकार्यं भवति वा उपधावर्णस्य वृद्धिकार्यम् अकारस्य वृद्धिकार्यं भ्रामयति इति वा भ्रामयति न गम् धातुः अस्ति चेत् किं भवति गमयति भ्रम् धातुः भ्रमयति तत्र वृद्धिकार्यं नास्ति भ्रमयति भ्रमयिष्यति अभ्रमयत् भ्रमयतु सम्यक् जानाति ज्ञापयति ज्ञापयति ज्ञापयिष्यति अज्ञापयत् ज्ञापयतु सम्यक् गच्छति गमयति गमयिष्यति सम्यक् अगमयत् गमयतु सम्यक् तिष्ठति स्थापयति
स्थापयति स्थापयिष्यति अस्थापयत् स्थापयतु सम्यक् बुध्यते बोधयति सम्यक् बोधयिष्यति अबोधयत् बोधयतु सम्यक् अस्तु इदानीं कृदन्तरूपाणि इत्युक्ते तवतु विषये किं रूपं भवति इति पश्यामः तत्र धातौ किमपि परिवर्तनं न भवति केवलं प्रत्ययः स्थापनीयः अग्रे उदाहरणार्थं पाटि इति निजन्तधातुः तत्र त इत्यस्य प्रत्ययः त अतः केवलं त योजनीयम् अतः पाटित त्रिषु लिङ्गेषु अपि रूपाणि भवन्ति अतः पाटितः पाटिता पाटितम् तादृशमेव तवतु रूपे अपि तत्र केवलं तवतु प्रत्ययः योजनीयं तवत् इति अतः पाटितवत् तदनन्तरं त्रिषु लिङ्गेषु अपि पाटितवान् पाटितवती पाटितवत् अतः सरलः एव किल कृदन्तरूपं केवलं तत्र योजनीयं निजन्तधातुः योगः कृत् प्रत्ययः अतः तादृशं तवतु इत्युक्ते तवत् निजन्तधातुः योगः तवत् पाटितवत् तादृशमेव सर्वेषु धातुषु अपि भवति अजन्तधातुषु एतादृशं हलन्तधातुषु एतादृशं भवति एतद् गम् इति तदेव बहुवारं न श्रुतं किं गम् धातोः निच् तवत्तु न श्रुतं भगिनि कुत्रापि न दृष्टं गम् इत् तथैव अस्तु भगिनि अग्रे सरेम अत्र तव्यत् अनियत् तुमुन्त्वा तत्र किं भवति इत्युक्ते तत्र लट् रूपं जानन्ति चेत् निजन्त लट् रूपं जानन्ति चेत् सरलः भवति पाठयति इति निजन्त लट् तत्र यति स्थाने इतुं तुमुन् प्रत्ययः तुम् तस्मात् पूर्वम् इकारः भवति अतः पाठयितुं पाठयित्वा पाठयितव्यं पाठनीयं तत्र त्वा इत्युक्ते त्वा पूर्वम् इ योजयतु सर्वेषु अपि तादृशमेव केवलम् अनियत् तत्र एव नीयम् इति भवति अन्ते सर्वेषु धातुषु नीयं नीयं नीयम् इति भवति अतः यति लट् रूपं जानन्तु आदौ निजन्त लट् रूपं किम् इति तदनन्तरं यति स्थाने इतुं तुमुन् रूपे इत्वा त्वान्तपदे इतव्यम् इति तव्यत् केवलं नीयम् इति अनीयरूपम् एतादृशं भवति सर्वेषु धातुषु अपि तादृशमेव अभ्यासं कुर्मः वा भगिनि पठति तस्य निजन्तरूपम् आदौ वदतु तदनन्तरं तुमुन् रूपं किं त्वा तव्यत् अनियत् पाठयति निजन्तं पाठयितुं पाठयित्वा पाठयितव्यं पाठनीयं सम्यक् नमति निच् न जाने भगिनि भ्रमः अस्ति यथा गम् भवति गमयति नमयति स्मरन्तु मकारान्तदातवः प्रसिद्धदातवः केवलं 4 एव गम् नम् रम् भ्रम् तेषु गम् गम्
नम नम रम हाँ भ्रम हाँ ओके ओके गम नम रम भ्रम हाँ नमयति रम नमयति हाँ गमयति नमयति रमयते नो चेत् रमयति हाँ तदनन्तरं भ्रमयति नमयति इति भवति नमयितुं नमयितुं नमयित्वा नमयितव्यं नमनीयम् सम्यक् शृणोति श्रावयति श्रावयति श्रावयितुं श्रावयित्वा and तद् किं किं वक्तव्यं भगिनि तुमुन् त्वा तव्यत् तुमुन् खलु त्वा तव्यत् अनीर् श्राव श्रावयितव्यं श्रावणीयं श्रावणीयं नत्वं तत्र नत्वं भवति जानाति ज्ञापयति पकारः ज्ञापयति ज्ञापयितुं ज्ञापयित्वा ज्ञापयितव्यं ज्ञापनीयम् सम्यक् पिबति पाययति पाययितुं पाययित्वा पाययितव्यं पायनीयम् सम्यक् लिखति लेखयति लेखयितुं लेखयित्वा लेखयितव्यं लेखनीयम् सम्यक् पश्यति दर्शयति द्रष्टुं दृष्ट्वा न दर्शयति इति निजन्तलट्रूपम् दर्शयितुं दर्शयित्वा दर्शयितव्यं दर्शनीयम् सम्यक् भगिनी तस्य लट् रूपं किं भवति दृश् धातोः निच् दर्शयति इत्येव खलु दर्शयति एव हा ददाति दापयति दापयितुं दापयित्वा दापयितव्यं दापनीयम् सम्यक् भवति भावयति भावयितुं भावयित्वा भावयितव्यं भावनीयम् सम्यक् कुप्यति कोपयति कोपयति कोपयितुं कोपयित्वा कोपयितव्यं कोपनीयम् सम्यक् अस्तु तत्र एव स्थगयामः वा आं भगिनि अस्तु किमपि संशयः अस्ति चेत् पृच्छतु नो चेत् समापयामः न भगिनि पुनः पठित्वा यदा सन्देहः ज्ञायते तदा पृच्छामि अस्तु भवती मङ्गलश्लोकं वदति वा आं भगिनि सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 श्रीगुरुभ्यो नमः हरिः धन्यवादः भगिनि भगिनि एकः संशयः अतिसन्धाय अभिसन्धाय अर्थं समानमस्ति वा किम् अति अधि वा सन्धाय अतिसन्धाय अभिसन्धाय दृष्ट्वा वदामि महोदय
अस्तु भगिनि एतद् सौन्दर्यलहरी श्लोकमध्ये अस्ति ऐ थिङ्क् सम् अस्तु 34th 35th श्लोकमध्ये अस्ति एतद् अस्तु अर्थं तु न जाने किन्तु एकैकं पुस्तके भिन्नं दत्तमस्ति मुद्रणं भिन्नम् अस्ति अतिसन्धाय अभिसन्धाय इति वेदान्तभारते तेषां पुस्तके तु अभिसन्धाय इति अस्ति अन्येषां पुस्तके अतिसन्धाय इति मुद्रणम् अस्ति अतः अर्थं भेदं किमपि भवति वा तदा इति एकवारं दृष्ट्वा वदामि अस्तु भगिनि अहं तद् श्लोकं प्रेषयामि भवत्यै उपसर्गः अस्ति इति कारणेन तत्र किम् अर्थः इति एकवारं दृष्ट्वा एव वदामि अस्तु भगिनि धन्यवादः भगिनि राम राम धन्यवादः